येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मित्रं चिरमित्रारन्ति क्षणैर्पुण्यैर्महर्षिभिरहर्निगं तोष्टूयमानोऽप्यगुणो। इदानीं गतदिवसे अवे ग्रहो वर्षप्रतिबन्धे इति सूत्रपर्यन्तं वयं दृष्टवन्तः। अवे ग्रहो वर्षप्रतिबन्धे तत्र वयं दृष्टवन्तः देवस्य अवग्रहः अथवा अवग्राहः इति वैकल्पिकरूपमस्ति। देवकर्तृकम् अवर्षणम् इत्यर्थः। वर्षप्रतिबन्धे किम् इति उक्तं। वर्षप्रतिबन्धे इति किमर्थम् उक्तं तर्हि तद् अस्माभिः पूर्वं चर्चितं। स एव विषयः पुनरेकवारं तत्र प्रसक्तः। अवग्रहः पदस्य इति अर्थात् पूर्वं चर्चितं। यदि अयम् अर्थः नास्ति तर्हि पदस्य छेदः इत्यर्थे अवग्रहः इति शब्दः भवति। तावत्पर्यन्तं वयं चर्चां कृतवन्तः। अग्रे गच्छामः। समानप्रकारस्य सूत्राणि भवन्ति अग्रेपि। इदानीं पश्यतु अग्रिमं सूत्रं प्रे वणिजाम् इति अग्रिमं सूत्रं। प्रे वणिजाम् इत्यत्र प्र इति उपसर्गः ग्रह धातु पूर्वसूत्राद् ग्रह इति अत्रापि अनुवर्तनं भवति। प्रे वणिजाम् इति अस्ति। अत्र ग्रह इति अनुवर्तते। ग्रह धातोः एव विषयः पूर्वसूत्राद् अनुवर्तते। तदनन्तरं पुनः विभाषा इत्यपि अस्ति। खञ्जप्रत्ययः अनुवर्तते। तद् यथा पूर्वं विभाषा इति अनुवर्तते। अनन्तरं कृदति। एतावत्पर्यन्तं वयं जानीमः। तर्हि अन्यदपि यथा पूर्वम् एकवारं पुनस्मारणाय अधिकाराः एते सन्ति। प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरि च कारके संज्ञायाम् इति अधिकाराः। प्रे वणिजाम् प्र इति प्रे इति सप्तमी एकवचनं, वणिजाम् इति षष्ठी बहुवचनं। तर्हि वणिजां मध्ये प्रचलितः शब्दः, तत्र सम्बन्धी शब्दः प्रेः। प्रे ग्रहे खञ् स्यात् वणिजां सम्बन्धी चेत् प्रत्ययार्थः। प्रत्ययस्य अर्थः यदि वणिक् सम्बन्धी अस्ति तत्र तेषां क्षेत्रस्य कोऽपि विषयः अस्ति तत्र इति। तदेव तत्र उच्यते प्रशब्दे उपपते ग्रहेः धातोः विभाषा खञ् प्रत्ययः भवति। प्रत्ययान्तवाच्यश्चेत् वणिजां सम्बन्धी भवति। तत्र वाच्यं वणिजां सम्बन्धी भवेत्, वणिक् विषयकं भवति। तत्र व्यवसायविषये तेषां तादृश कश्चन अर्थः भवति चेत् ततः किं भवति इत्युक्तं, ततः खञ् प्रत्ययः भवति इति। खञ् प्रत्ययः विकल्पेन भवति। अत्र वैशिष्ट्यं वैकल्पिकमस्ति। विकल्पेन भवति इति अत्र वैशिष्ट्यमस्ति। विकल्पेन विकल्पविधिः अस्ति अयं विषयः। तर्हि पुनरेकवारं तस्य विवरणं पश्यामः। प्रशब्दे उपपते प्र उपपते ग्रह धातु प्रग्रह इति भवति। प्रशब्दे उपपते विभाषया खञ् प्रत्ययः भवति, विकल्पेन खञ् प्रत्ययः भवति। प्रत्ययान्तवाच्यः वणिजां सम्बन्धी भवति। प्रत्ययान्तवाच्यः इति प्रत्यययोजनानन्तरं तत्र तस्य अर्थः वणिक् सम्बन्धी कपि अर्थः अस्ति चेत् तत्र एवं भवति इति अस्ति। वणिक् सम्बन्धी विषयः अस्ति। एतदेव सिद्धान्तकौमुद्यामपि एवमेव दत्तमस्ति। प्रे ग्रहेः खञ् वास् वणिजां सम्बन्धी चेत् प्रत्ययार्थः। इदानीं तदेव उक्तं। प्रग्राहः इति तत्र प्रग्राहः इति तस्य एवम् अर्थः अस्ति। तुलासूत्रमिति यावत् इति अस्ति। तुलाप्रग्राहेण चरति, तुलाप्रग्रहेण वा इति। तत्र वणिक् सम्बन्धी
तत्र यदस्ति तुलासूत्रम् इत्युक्ते प्रग्राहः तुलासूत्रं। तुलासूत्रम् इत्युक्ते यदा किं वदति तत् तराजु इति वदति खलु, तत्र यद् मापनस्य यदस्ति तद् तुला इति उच्यते। तस्य मध्यभागे यः रज्जु भवति, सूत्रं भवति, तत्र तद् वस्तुतः तुलासूत्रम् इत्युच्यते। तदेव तुलाप्रग्राहेण चरति इति अस्ति। तुलाप्रग्राहेण चरति इत्युक्ते यदा कश्चन वणिक् तस्य तुला इत्यस्य मध्ये यत् सूत्रमस्ति तत् सूत्रं गृहीत्वा एवं भ्रमणं करोति इत्यर्थः। तदेव तुलाप्रग्राहेण चरति इति। प्रग्राहस्य एवम् अर्थः भवति, तुलाप्रग्राहेण चरति इति। एकनिमेषः। तुलाप्रग्राहेण चरति इति उक्तं। तत्र तस्य एवं प्रग्रह इति अस्ति। प्रग्रह तुलाप्रग्राहेण चरति इत्यत्र प्रग्राहेण इत्यपि भवति, प्रग्रहेण इत्यपि भवति। तत्र ग्रहधातुः अस्ति, तस्मात् अस्माभिः पुनः तस्मिन् विषये चर्चा करणीया नास्ति। कारणं तस्मिन् विषये इतः पूर्वमपि ग्रहधातोः विषये वयं चर्चां कृतवन्तः। तेन कारणेन प्रक्रियामपि वयं पूर्वं दृष्टवन्तः, अवग्रहः प्रग्रहः इत्यादिकं। केवलम् एतत् वदामि, उपसर्गपूर्वक ग्रहधातु तावदेव। ग्रहधातोः अन्यप्रत्ययः, बाकी विकल्पेन तत्र अन्य सर्वं भवन्तः जानन्ति, पूर्वतन उदाहरणेषु वयं पठितवन्तः, तस्मात् वक्तव्यं नास्ति। प्रग्राहः इत्यपि रूपं भवति। यदि खञ्जप्रत्ययः न भवति, खञ्जप्रत्ययस्य अभावे तुला प्रग्रहः इत्यपि भवति। तदपि वयं जानीमः, ग्रह वृ दृ निश्चि गमश्च इति सूत्रं। तेन सूत्रेण तत्र किं भवति, अप् प्रत्ययः भवति। अप् प्रत्ययः भवति चेत् तुला प्रग्रहः प्रग्रहः इत्यपि रूपं भवति। तत्र तर्हि उभयदा भवति। वैकल्पिकखञ्ज, विकल्पेन खञ्जप्रत्ययः भवति। खञ्जप्रत्ययः यदि नास्ति तर्हि तत्र तस्मिन् स्थाने किं भवति, अप् प्रत्ययः भवति। अप् प्रत्ययः भवति चेत् ह्रस्व शब्दः भवति, प्रग्रहः इति भवति। तो प्रग्रहः इत्यपि रूपमस्ति, प्रग्राहः इत्यपि रूपमस्ति। अर्थः समानः, अर्थे भेदः नास्ति, अर्थः तु समानः एव भवति इति तस्य विवरणमस्ति। तुलाप्रग्राहः इत्युक्ते तुलासूत्रम् इत्यर्थः। तुलाप्रग्राहः नाम तुलासूत्रम् इत्यर्थः। तुलाप्रग्राहेण चरति इति उदाहरणं तत्र चर्चितं। तस्मिन् विषये अत्रापि अस्ति, पश्यतु। प्रेवणिजां अपः अपवादः तुलासूत्रमिति व्याख्यानादिति यावत् तत्र तुलाघटा इति तत्र तस्य विवरणं दत्तम्। अग्रिमं सूत्रं रश्मौ च इति अग्रिमं सूत्रं। विषयः अनुवर्तते रश्मौ च। यदा रश्मि इति अर्थः भवति, रश्मौ च इत्यस्य कः अर्थः? तत्र रश्मौ इति सप्तम्यन्तं पदं, रश्मौ इति सप्तम्यन्तं पदं, रश्मौ च। तस्मात् एतत् सर्वम् अनुवर्तते अत्रापि। किं किं, यदा ग्रहः इत्यनुवर्तते, अवोग्रह अवे ग्रहो इति सूत्रात्, पूर्वसूत्रात् प्रे इत्यनुवर्तते। प्रे प्र उपसर्गे प्र उपपदे खञ् प्रत्ययः भवति। कथं भवति? विकल्पेन भवति, विभाषा अनन्तरं कृत् प्रत्ययः कृत् भवति इति। यथा पूर्वम् अत्रापि अनुवृत्ति अस्ति, प्र इति अधिकानुवृत्ति, पूर्वसूत्रात् प्र इत्यपि अनुवर्तते। तर्हि प्र उपसर्गपूर्वक ग्रहधातोः पुनरपि रश्मौ अर्थे गम्यमाने। रश्मौ इति किमस्ति? रश्मि इति अर्थः। रश्मि इत्युक्ते यदा यदा हिन्दीभाषायां लगाम् इति वदति, यदा अश्वानां सर्वम् एक नियन्त्रणाय यद्भवति, तद् रथादीनां सर्वं रथेषु अश्वैः सह यदा बन्धनं कृत्वा सूतस्य हस्ते तं नियन्त्रयितुं यद् सूत्रं भवति, यद् भवति, तद् रश्मि इत्युच्यते। तदेव अत्र रश्मि इत्यस्य अर्थः। रश्मि इत्युक्ते
तत्र यत् नियन्त्रणस्य कृते यत् रज्जु भवति तद् रश्मि इत्युच्यते। अत्र रश्मौ अर्थे गम्यमाने, रश्मौ अर्थे गम्यमाने एवं भवति इत्यर्थः। अर्थात् तत्र प्रशब्दे उपपदे ग्रहेः धातोः विभाषा खञ्जप्रत्ययः भवति, रश्मिश्चेत् प्रत्ययान्तेन अभिधीयते। प्रत्ययान्तेन रश्मिः अभिधीयते चेत्, प्रत्ययान्तेन रश्मिः अभिधीयते चेत् इति उक्तम्। अर्थात् पश्यतु, अत्र ग्रहः विभाषा प्रे इति वर्तते इत्युक्ते अनुवर्तते। प्रशब्दे उपपदे ग्रहेः धातोः विभाषया खञ्जप्रत्ययः भवति, रश्मिश्चेत् प्रत्ययान्तेन अभिधीयते। अर्थात् रश्मि अर्थः प्रत्ययान्तः। किं नाम रश्मि नाम रज्जु अस्ति। कथं पश्यतु, रथादियुक्तानाम् अश्वादीनां संयमनार्था रज्जु रश्मिरिह गृह्यते इति। अत्र रश्मि शब्दस्य सूर्यस्यापि रश्मिः अस्ति, सूर्यस्यापि रश्मिः अस्ति, परन्तु सः अर्थः अत्र न गम्यते। सः अत्र अर्थः विवक्षितः नास्ति। अत्र अर्थः विवक्षितः अस्ति, एषः अर्थः विवक्षितः अस्ति। कः अर्थः? एषः अर्थः रथादियुक्तानाम् अश्वादीनां संयमनार्था रज्जु इति रश्मिरिह गृह्यते। तत्रापि उदाहरणं सेम् समानमस्ति। प्रग्रवाः प्रग्रह इति वैकल्पिकमस्ति। अन्यथा यथा पूर्वमुक्तं तद्वत् एवमेवं तिष्ठति, एवमेवं तत्र तिष्ठति। प्रग्राह इति प्रग्राह प्रग्रह इति भवति। एतद् वयं दृष्टवन्तः। तत्र रूपद्वयम् अत्रापि भवति। यदि खञ्जप्रत्ययः भवति चेत् प्रग्राह, अप् प्रत्ययः भवति चेत् प्रग्रह इति वैकल्पिकमस्ति। खञ्जप्रत्ययः विकल्पेन भवति। यदि तत्र खञ्जप्रत्यय अभावपक्षे अप् प्रत्ययः भवति। इतोपि अस्ति, तर्हि इतोपि तत्र अग्रे गच्छामः वयम्। अग्रिमं सूत्रमस्ति रश्मौ च इति अभवत्। तत्र प्रे उपपदे ग्रहधातोः खञ् रश्मावपि वाच्ये इत्यर्थः इति बालमनोरमा। च इति च शब्दः उक्तसमुच्चये, अर्थात् पूर्वोक्त सर्वं समुच्चयः अत्रापि भवति। प्राशब्दे उपपदे ग्रहधातोः विकल्पेन एतत् सर्वं चकारग्रहणेन अत्रापि भवति इति च शब्दः उक्तसमुच्चये इति उक्तम्। तर्हि एतस्य सूत्रस्य अर्थः इदानीम् अवगतः स्यात्, एतस्य विवरणमपि ज्ञातं स्यात् इति अहं भावयामि। समानार्थः प्रक्रिया तु द्रष्टव्या इदानीं विशेषतया नास्ति। पूर्वं बहुवारं उपसर्गाव उपसर्गग्रहधातोः विषयः आगतः अस्ति। इदानीम् अग्रे गच्छामः। अग्रिमधातु वृणोतेराच्छादने इति धातु। वृणोतेः आच्छादने इति द्विपदं सूत्रम्। वृणोतेः आच्छादने इति द्विपदं सूत्रं। वृणोतेः इति पंचमी एकवचनं। वृणोतेः इत्युक्ते वृ धातोः इत्यर्थः। वृण्यवर्णे तत्र धातुः अस्ति वृण्यवर्णे इति धातोः, तस्मादिदं तत्र भवति। वृ धातु इतः पूर्वमपि दृष्टमिति मन्ये। वृण्यवर्णे इति अस्ति, तत्र स्वादिगणे भवति। तत्र वृणोति वृणुतः वृण्वन्ति, वृणोषि वृणुतः वृणुथ, वृणोमि वृणुवः वृण्वः वृण्वः वृण्मः इति रूपमस्ति। उभयपदी अस्ति, तेन कारणेन तत्रापि अस्ति वृणते वृण्वादे वृण्वते वृणुषे वृण्वादे वृण्वद्वे इति, तत्रापि वृणुद्वे इति तत्रापि रूपमस्ति, उभयपदी अस्ति इति कृत्वा इति वृण्यवर्णे इति धातुपरिचयः एवमस्ति। धातुपरिचयानन्तरं वयं तत्र पश्यामः वृणोतेः आच्छादने इति उक्तम्। वृणोतेः आच्छादने इत्यस्य आच्छादनार्थे गम्यमाने, आच्छादनार्थे गम्यमाने इत्यर्थः। सप्तमी एकवचनम्। आच्छादने इति सप्तमी एकवचनं। वृणोतेः इति पूर्वसूत्रात् प्रे इति अनुवर्तते। प्र उपसर्गपूर्वक वृधातु, प्र उपसर्गपूर्वक वृधातोः तत्र किमस्ति? वृधातु, तस्माद् खञ्जप्रत्ययः विकल्पेन भवति। विकल्पेन खञ्जप्रत्ययः भवति यदि तत्र अर्थः आच्छादनम् इति अर्थः भवति चेत्। प्रवारः इति शब्दः अस्ति। प्रवारः प्रवरः आच्छादनम् इत्यर्थः।
ब्लाङ्केट् इत्यर्थे प्रवारः अनन्तरम् आच्छादनं सर्वमपि प्रवारः भवितुमर्हति सामान्यतः तस्मिन् अर्थे प्रयुज्यते प्रवारः प्रवरः इति रूपद्वयं तत्र भवति विभाषा प्र इति वर्तते प्रशब्दे उपपदे वृणोतेः धातोः विभाषा खञ् प्रत्ययः भवति प्रत्ययान्तेन चेत् आच्छादन विशेष उच्यते तस्य प्रत्ययान्त शब्दस्य अर्थः आच्छादनम् इति भवति चेत् इति अर्थः प्रशब्दे उपपदे वृणोतेः विभाषा खञ् प्रत्ययः भवति इति अर्थः प्रत्ययान्तेन चेत् आच्छादन विशेषः उच्यते आच्छादन विशेषः इति अर्थः गम्यते चेत् इति अर्थः प्रावारः प्रवरः प्रावारः प्रवरः इत्यत्र प्रक्रियायाः विषयः एव नास्ति अत्र विभाषा प्र इत्येव इति सिद्धान्तकौमुद्याम् अस्ति अर्थात् सिद्धान्तकौमुद्यां शार्ट् अस्ति अर्थात् पूर्वम् एतत् सर्वं विवृतम् अस्ति इति कृत्वा आचार्यः तस्य अधिकविवरणं न कृतवान् अत्र पश्यामः मनोरमायां प्रे उपसर्ग उपपदे वृ धातोः खञ् वा स्यात् आच्छादने अर्थे इत्यर्थः प्र उपसर्गे वृ धातोः खञ् वा स्यात् तत्र एवमस्ति प्रे उपपदे वृ धातोः खञ् स्यात् आच्छादने इत्यर्थः तत्र पक्षे अप् प्रत्ययः भवति वैकल्पिकविधि विकल्पेन विधीयते तस्मात् यदि खञ् प्रत्यय अभाव पक्षे ग्रह एतत् सूत्रम् अस्माभिः जानीमः ग्रह वृ गृ इति वृ तत्रापि अस्ति वृ ग्रह वृ इति तत्र अस्ति तेन अप् प्रत्ययः भवति तर्हि प्रावारः इति पट इत्यर्थः वस्त्रम् इत्यर्थः तत्र उपसर्गस्य खनि इति दीर्घः भवति प्र इत्यस्य दीर्घः भवति प्रक्रियां पश्यामः वयं तत्र ग्रह इत्यस्य स्थाने किं भवति व्र इति भवति प्र व्र आ खञ् प्रत्ययपक्षः एषः खञ् प्रत्ययपक्षे पश्यतु प्रावृ आ इति स्थिते अचोनिडिति इति सूत्रेण तत्र वृद्धि भवति तर्हि वा ऋ इति भवति आ इति भवति वार इति भवति न प्र अनन्तरं वार इति भवति तर्हि प्र इत्यस्य दीर्घः भवति तद् वयम् इतः पूर्वं दृष्टवन्तः यदा तत्र मनुष्यजाति इति विषयः अस्ति खलु किं सूत्रमस्ति उपसर्गस्य खनि अमनुष्ये बहुलम् इति सूत्रमस्ति उपसर्गस्य खनि अमनुष्ये बहुलम् इति सूत्रेण तत्र उपसर्गस्य दीर्घः भवति उपसर्गस्य दीर्घः भवति चेत् तत्र प्रावारः इति भवति प्रावारः नास्ति न प्रवारः इत्येव अस्ति उपसर्ग प्रवारः इत्येव अस्ति क्षम्यताम् प्रवारः मम मनसि कथञ्चित् प्रावारः इति कुत्रचित् मुद्रणे प्रवारः इति दृष्टं वा एकक्षणम् अत्र मुद्रणे प्रावारः इति दृश्यते तदेव मम मनसि तस्मिन् विषये एकक्षणम् अत्र पश्यामः अस्ति उपसर्गस्य खनि इति दीर्घः भवति इति अस्ति तत्र वै दीर्घः अस्ति प्रावारः इति भवति एतत् सूत्रमपि अस्माभिः दृष्टमस्ति पूर्वम् उपसर्गस्य मनुष्यजाति बहुलमिति प्रावार इति इदं सूत्रं द्वित्रिवारं न बहुवारम् आगतम् अहं विवरणमपि कृतवान् भवन्तः स्मरन्ति अन्यथा पूर्वतनविषयान् एकवारं पश्यतु प्रावारः इति भवति इति एकं रूपं भवति अपरं रूपम् एवं भवति तत्र प्रवृ इति भवति प्रवृ अ इति अप्पु प्रत्ययः भवति अत्र अप्पु प्रत्ययः भवति चेत् अन्यत् किमपि न भवति तत्र अप्पु प्रत्ययः भवति चेत् प्रवृ अ अनन्तरं प्रवरि गुणः भवति
वर् इति गुणः भवति चेत् वर् अनन्तरम् आ मिलित्वा प्रवर तस्मात् सुप्रत्ययरुक्ते विसर्गे प्रवरः इति रूपं भवति। एवं रूपद्वयं तत्र अस्ति। प्रावारः प्रवरः इति रूपद्वयं तत्र विषयः अस्ति। इदानीं तदेव अस्ति वृणोतेराच्छादने इति सूत्रं। वृणोतेराच्छादने इति सूत्रस्य विवरणम् अत्र समाप्तं। विभाषा प्रा इत्येव प्रावारः प्रवरः तत्र अर्थे भेदः नास्ति। अर्थे भेदः नास्ति, शब्दे भेदः अस्ति। प्रावारः इत्यपि उच्यते, प्रवरः इत्यपि उच्यते। कुत्रचित् अर्थभेदः अपि भवति, अत्र तु तथा नास्ति। अत्र केवलं प्रत्ययस्य भेदः। वैकल्पिकविधि विकल्पेन विधीयते खञ्जप्रत्ययः, तेन कारणेन खञ्जपक्षे प्रावारः इति शब्दः भवति, अन्यथा प्रवरः इति अप् प्रत्यये प्रवरः इति भवति। अनन्तरं उभयतापि तस्य अर्थे भेदः नास्ति, आच्छादनम् इत्येव अर्थः भवति। परौ भुवो अवज्ञाने इति अग्रिमं सूत्रम्। परौ भुवो अवज्ञाने इति सूत्रमस्ति। तत्र परौ भुवो अवज्ञाने इत्यस्य एवमेव तत्रापि एवमेवमस्ति। परि कर्तृभिन्नकारके अर्थे वयं जानीमः पूर्वतनं यत् सर्वं परौ भुवो अवज्ञाने। परौ इति सप्तमी एकवचनं, भुवः इति पंचमी एकवचनं, अवज्ञाने इति सप्तमी एकवचनं। परौ सप्तमी एकवचनं, भुवः इति पंचमी एकवचनं, अवज्ञाने इति सप्तमी एकवचनं। खञ् प्रत्ययः विधीयते, विकल्पेन विधीयते, कृत् इति तस्य नाम संज्ञा। एवं खञ् प्रत्ययस्य अपि अनुवृत्ति विभाषा इति अनुवर्तते, कृञ् इति कृत् इति अनुवर्तते। अन्य अधिकाराः यथा पूर्वं। तर्हि अकर्तरिकारके कर्तृभिन्नकारके भावार्थे परि उपसर्गपूर्वक भूधातोः विकल्पेन खञ् प्रत्ययः भवति। कस्मिन् अर्थे? यदि अर्थः अवज्ञानम्, अनादरः, तिरस्कारः इत्यादि अर्थः भवति चेत् अवज्ञाने, अवज्ञाने इत्युक्ते असत्कारः इत्यर्थः। असत्कारः इत्युक्ते अनादरः, तिरस्कारः इत्यादि अर्थः भवति। विभाषा इत्येव परिशब्दे उपपदे भवतेः धातोः विभाषा खञ् प्रत्ययः भवति अवज्ञाने गम्यमाने। अवज्ञान असत्कारः, अवज्ञानम् असत्कारः इत्यर्थः। तत्र एवमस्ति। परिशब्दे उपपदे भवतेः धातोः विभाषा खञ् प्रत्ययः भवति अवज्ञाने, प्रत्ययः भवति अवज्ञाने गम्यमाने इति। परिभावः परिभवः इति रूपद्वयम्। अर्थात् परिभावः इत्युक्ते निन्दा इत्यर्थः अथवा अनादरः, तिरस्कारः इत्यादि अर्थः भवति तस्य। अवज्ञानम्, अवज्ञानम् इत्यस्य अर्थः अवज्ञानम् इत्यस्य असत्कारः इति अर्थः तस्य। तर्हि परिशब्दे उपपदे भवतेः धातोः, भवतेः धातोः इत्युक्ते भूधातोः इत्यर्थः, विकल्पेन खञ् प्रत्ययः भवति इति तस्य सूत्रस्य अर्थः। कस्मिन् अर्थे भवति? अत्र तत्र अवज्ञानम्। अत्र सिद्धान्तकौमुद्यां परिभावः परिभवः इत्येव सूत्रार्थः तु विशेषतया दत्तं नास्ति। असत्कारः इत्यर्थेव भवति खञ् प्रत्ययः, अन्यथा अप् प्रत्ययः भवति परिभवः इति भवति, परिभवः इति भवति। तत्र उभयतापि भवति। परिभवः इति विकल्पेनापि भवति रूपं, कारणम् अयं विधिः विकल्पविधिः अस्ति। तर्हि परिभावः परिभवः इति अवज्ञानार्थेपि भवति। यदि अवज्ञानार्थः नास्ति, केवलं सर्वतः भवनम् इत्येव अर्थः अस्ति चेत् परिभवः इति भवति। तत्र केवलम् अप् प्रत्ययः भवति इति भेदः। इत्युक्ते अवज्ञाने अर्थे रूपद्वयं, परिभावः इत्यपि अस्ति, परिभवः इत्यपि अस्ति। सर्वतो भवनम् इत्यर्थे एकमेव रूपं भवति परिभवः, तत्र परिभावः इति न भवति, कारणं तत्र खञ् प्रत्ययः न भवति। तर्हि
एतस्य रूपद्वयं दृश्यते परिभावः इत्यपि प्रथमं परिभवः इत्यपि तस्य आशयः कः खन्यप्रत्ययः विकल्पेन भवति अवज्ञाने गम्यमाने खन्यप्रत्यय अभावपक्षे अप्पप्रत्ययः भवति तर्हि परिभावः परिभवः उभयरूपद्वयमपि अनादरार्थे अस्ति तदनन्तरं यदि अवज्ञानम् अनादरः अर्थः नास्ति चेत् केवलम् अप्पप्रत्ययः भवति नित्यं तत्र तु सर्वतो भवनं परिभवः इति भवति अर्थः तस्य इति तस्य विवरणमस्ति पश्यतु अत्र परि इत्युपपदे अवहेलनवृत्तेः भूधातोः खन्यप्रत्ययः स्यात् इति सूत्रार्थः परि इत्युपपदे अवहेलनवृत्तेः भूधातोः खन्यप्रत्ययः स्यात् इति तस्य सूत्रस्य अर्थः अत्र दत्तः अस्ति तस्माद् वयं पश्यामः परि इति अस्ति परि अनन्तरं भू अनन्तरं आ इति अस्ति परि भू आ इति अस्ति तत्र तत्र एतत् सर्वं यथा पूर्वं तत्र अस्ति परिभू इति स्थिते तत्र किं भवति परिभवः इति भवति परिभावः इति भवति यत्र खन्यप्रत्ययः भवति चेत् परि औ आ आवादेशे परिभाव इति भवति तस्मात् सुप्रत्ययरुक्ते विसर्गे परिभावः इति एकं रूपं परिभावः इति यदि अप्पु प्रत्ययः भवति चेत् तत्र गुणः अवादेशः भवति तत्र भवति परिभावः इति रूपं भवति इति रूपद्वयं तस्मिन् अर्थे अनादरार्थे एवं रूपद्वयं भवति अनादरार्थः नास्ति चेत् एकं रूपं भवति परिभवः इति तस्य अर्थः अस्ति सर्वतः भवनम् इति तस्य अर्थः सर्वत्र यथा परिभवः इति भवति अवज्ञाने किम् इति प्रश्नः उत्तरं सर्वतः भवनं परिभवः इति अस्ति सर्वतः भवनं परिभवः इति तस्य आशयः इति सूत्रस्य अर्थः इति एतावत्पर्यन्तं खन्यप्रत्ययः विवृतः एतावत्पर्यन्तं खन्यप्रत्ययस्य विवरणम् अभवत् कारणं तत्र अच् प्रत्ययस्य अनन्तरम् अप्पु प्रत्ययस्य अपवादः आसीत् खलु एषः खन्यप्रत्ययः एरच् अनन्तरं रुदोरप् इदानीम् एरच् अनन्तरं रुदोरप् इति सूत्रद्वयं वयम् अत्र पठामः किमस्ति एरच् इति प्रथमं सूत्रं तस्मिन् गणे एरच् इति सूत्रम् एः अच् इति द्विपदं सूत्रम् एः अच् एः इति किमस्ति एः इति पञ्चम्यन्तं पदम् इवर्णान्तस्य इत्यर्थः इवर्णान्तात् इत्यर्थः एः इत्युक्ते इवर्णान्तात् धातोः इत्यर्थः एः एः इति इ इत्यस्य पञ्चमी एकवचनम् एः इत्युक्ते इकारान्तात् अच् प्रत्ययः भवति भावार्थे अथवा कर्तृभिन्नकारके अर्थे कारण अनुवृत्ति तु अधिकारः तु यथा पूर्वं चलति अकर्तरिचकारके संज्ञायाम् अनन्तरं भावे इति अर्थात् कर्तृभिन्ने कारके कर्तृभिन्नकारके अनन्तरं किमस्ति कर्तृभिन्नकारके भावे भावार्थे च किं भवति भावार्थे च इवर्णान्तधातोः यह धातुः इवर्णान्तः भवति इवर्णान्तात् धातोः भावे अर्थे अच् प्रत्ययः भवति इत्यर्थः एरच् इति जानीमः चयः जयः इत्यादि रूपाणि तत्र भवन्ति यदा पश्यतु अत्र एरच् इत्यस्य इवर्णान्तात् धातोः भावे अकर्तरिचकारके इति प्रकृतम् अनुवर्तते यावत् कृत्यल्युडो बहुलं तत्तु सर्वदा स्मरतु कारणं भावे अकर्तरि भावे च एतत् इति सूत्रम् अनन्तरं किम् अकर्तरिचकारके संज्ञायां भावे इति कृत्यल्युडो बहुलं पर्यन्तम् अनुवर्तते इत्युक्ते 33113 वयं तु इदानीं 3356 मध्ये स्मः
अर्थात् इदानीमपि बहूनि सूत्राणि सन्ति अग्रे तत्र एतस्मिन्नेव अर्थे भावार्थे अनन्तरं कर्तृभिन्नकारके अर्थे सूत्रार्थः एवमस्ति एरच् इत्यस्य इवर्णान्तात् धातोः भावे अकर्तरिचकारके संज्ञायाम् अच् प्रत्ययः भवति इत्यर्थः इवर्णान्तात् धातोः भावे अकर्तरिचकारके संज्ञायाम् अच् प्रत्ययः भवति अच् प्रत्ययः भवति राइट प्रत्ययः रूपे अधिकभेदः न भवति कारण केवलं कञ् प्रत्ययः भवति चेत् किञ्चित् भेदः भवति अन्यथा अच् प्रत्ययः अप् प्रत्ययः एतेषु भेदः अधिकः न स्वरभेदः अस्ति स्वरभेदार्थं तत्र वैशिष्ट्यमस्ति अन्यत् किमपि तत्र नास्ति पश्यामः वयं यदा चयः इति रूपमस्ति चयः इति अस्ति भावार्थे अस्ति चयः इति चयः इति चयनं चयः इति अस्ति चयनं चयः चयः इत्युक्ते चयनं चिह्नचयने इति धातु चयः जयः चयः जयः इति रूपद्वयं तत्र दत्तमस्ति इकारान्तधातूनां विषयः अस्ति तत्र एवमस्ति इकारान्तधातुः अस्ति खलु चिह्नचयने इति धातु इतः पूर्वं दर्शितं मया तेन कारणेन इदानीं न दर्शयिष्यामि ची धातोः अप्रत्ययः अच् प्रत्ययः तत्र गुणः भवति चे इति भवति अप्रत्ययः भवति अयादेशः भवति चय इति भवति अयादेशः तस्मात् सुप्रत्ययुक्ते विसर्गे चयः इति भवति एवमेवं जी जयः जी धातोः जयः इति भवति तत्र जी धातुः अपि वयं भवन्तः जानन्ति पश्यतु जि जये इति भुवादि धातु जयति इति रूपं भवति सर्वदा स्मरतु जयते इति तु केवलम् एकत्रैव भवति अन्यत्र सर्वत्र जयति इत्येव प्रयोगः करणीयः तर्हि जी धातु भवति चेदपि एवमेव जी धातु अच् प्रत्ययः जी धातोः अच् प्रत्ययः गुणः सार्वधातुकः अच् प्रत्ययः अनन्तरं जय सुप्रत्ययस्य विसर्गे जयः इति चयः अनन्तरं जयः इति रूपद्वयं तत्र भवति तत्र यदि इवर्णान्तधातूनां विषये वार्तिककारः तत्र इतोपि किञ्चित् योजयति वार्तिककारः किं योजयति भयादीनाम् उपसंख्यानम् इति करोति नपुंसके क्तादि निवृत्त्यर्थम् इति अस्ति भयादीनाम् उपसंख्यानं भयादि शब्दानां तत्र किं करणीयं भयादीनाम् उपसंख्यानं नपुंसके क्तादि निवृत्त्यर्थम् इति तत्र वार्तिकम् तत्र एवमस्ति भय आदि शब्दानां किं करणीयं सिद्ध्यर्थं भी प्रवृत्ति धातुभ्यः अच् प्रत्ययस्य विधानं करोति कारण भी इत्यादि दीर्घ इकारान्त धातवः वस्तुतः अत्र सूत्रे ह्रस्व इकारान्त धातूनां विषये उल्लेखः अस्ति ह्रस्व इकारान्त धातोः इ इति ह्रस्वः तस्मात् अच् प्रत्ययः भवति इति उक्तम् वार्तिककारः भयादीनां दीर्घ इकारान्त धातूनां विषये उल्लेखः उपसंख्यानं कर्तव्यं तदपि योजनीयम् इति आचार्यस्य मतं वार्तिककारस्य मतं किमर्थं तत्र करणीयमिति अन्यथा तत्र नपुंसके ता इति भवति नपुंसके भावे तः इति सूत्रमस्ति नपुंसके भावे तः इति सूत्रेण तत्र तप्रत्ययः भवितुम् अर्हति तद् अभीष्टं नास्ति नपुंसके भावे त इति सूत्रेण तप्रत्ययस्य भवितुम् अर्हता अस्ति तस्य निवृत्तिनिमित्तं तथा तप्रत्ययः न भवेत् इति कृत्वा तत्र एरच् इति सूत्रेण सह तत्र किं भवति तत्र अन्यथा किं भवति तत्र नपुंसके भावे तः इति सूत्रं किं भवति परसूत्रमस्ति अपवादसूत्रमस्ति तेन कारणेन किं भवति एरच् इति सूत्रस्य बाधा भवति तत्र यत्र दीर्घ इकारान्त शब्दानां विषये तत्र किं भवति नपुंसक एरच् इति बाधा भवति नपुंसक तत्र भावः भवति तप्रत्ययः भवति भीतम् इत्यादि रूपाणि भवन्ति तत्र तप्रत्ययः
प्रत्ययः भवति भीतम् इत्यादि रूपाणि भवन्ति तत्र भीतः इति रूपमस्ति तत्र सः भिन्नः विषयः नपुंसके भीतम् इति रूपं भवति तथा रूपं नास्ति तस्मात् तत्र तदर्थं तत्र एतदुक्तं भयादीनाम् उपसंज्ञानं कर्तव्यम् इति तत्र धातुः अस्ति निभि भये एतदस्ति निभि भये इति धातुः अस्ति पश्यतु बिभेति इति शब्दः बिभेति बिभितः बिभीतः बिभ्यति इति शब्दः तत्र तत्र किं भवति भी धातु तत्र दीर्घैकारान्तः भवति भी धातोः अपि अच् प्रत्ययः भवति तर्हि फे इति भवति गुणः भयार् इति भवति तत्र भय इति शब्दः भवति तस्मात् नपुंसकलिङ्गे सुप्रत्ययमादेशे पूर्वरूपे भयम् इति रूपं भवति सुप्रत्ययस्य भवन्तः जानन्ति अमादेशस्य पूर्वरूपं नपुंसकलिङ्गप्रकरणं पश्यतु सुप्रत्यय अमादेशे पूर्वरूपे भयम् इति रूपं भवति एवमेव तत्र भयम् इत्यपि अस्ति वर्षम् इत्यपि अस्ति तत्र केचन शब्दाः योजिताः सन्ति तत्र भयादि गणे ये शब्दाः भवन्ति तेषां सर्वेषां विषये एवं भवति तत्रापि इकारान्तत्वं नास्ति तत्र पश्यतु वर्षम् इति अस्ति वर्षम् इति शब्दः कस्मात् निष्पद्यते वृ षु पश्यतु वृषधातु वृषसेचन हिंसा संक्लेशनेषु इति धातुः अस्ति वर्षति वृषु सेचन हिंसा संक्लेशनेषु इति परन्तु वृषु सेचनार्थे एव प्रसिद्धमस्ति वर्षति इति वयं जानीमः मेघः वर्षति हिंसां करोति इत्यर्थे वर्षति इति न प्रयोगः परन्तु कदाचित् वयं वदामः यदा कोऽपि एकः अपरं दृष्ट्वा बहु किमपि गाली इत्यादि बहु यदि अपमानास्पदं किमपि सः वर्षितवान् इति वयं वदामः सः वर्षति तस्य उपरि इति प्रयोगः भवति एवम् आलङ्कारिकप्रयोगः वर्षति इति वर्षति वर्षतः वर्षन्ति बरसता है वर्षसि वर्षतः वर्षता वर्षामि वर्षावः वर्षामः इति प्रयोगः भवति अस्तु वृषधातोः प्रयोगे भी वृषधातोः प्रयोगे वर्षम् इति रूपं भवति वर्षम् इति रूपम् तत्र भयादीनाम् उपसंख्यानमिति वार्तिकेन अच् प्रत्ययः वृषु वृष इति भवति वृ अनन्तरं ष वृषधातु वृषधातोः आ तत्र एवमेवं भवति तत्र वृषधातोः लघुपथगुणः पुगन्धलघुपथस्य इति तेन किं भवति वर्ष इति वर्ष आ वर्ष इति भवति सुप्रत्ययमादेशे पूर्वरूपे वर्षम् इति सुप्रत्ययः अमादेशः पूर्वरूपं वर्षम् इति रूपं भवति तावदेव तत्र तस्मिन् विषये वक्तव्यमस्ति अग्रे गच्छामः वयम् अग्रिमं सूत्रमस्ति ऋदोरप् इति सूत्रं तत्र अग्रिमं सूत्रं ऋतोः अप् पश्यतु ऋतोः अप् इति अस्ति ऋतोः इत्युक्ते किमस्ति ऋतोः इत्युक्ते ऋत् उश्च ऋतोः ऋत् च उश्च तयोः समाहारद्वन्द्वः ऋतुः तत्र ऋतुः इति वस्तुतः कथं पुल्लिङ्गं भवति इति सौत्रं पुंस्त्वम् इति अस्ति अर्थात् तद् सूत्रकारेण कृतं पुल्लिङ्गत्वम् अस्ति तस्य ऋत् च उश्च तयोः समाहारद्वन्द्वः कारण समाहारद्वन्द्वे सामान्यतः नपुंसकलिङ्गं भवति तस्मात् तत्र परन्तु ऋतुः इति अस्ति ऋतुः इति पुल्लिङ्गे प्रयोगः अस्ति ऋतुः इति समाहारद्वन्द्वः अस्ति
तर्हि तदेवं पाणिनेः अधिकारः, पाणिनेः स्वातन्त्र्यं, सौत्रं पुंस्तम् इति वयं वदामः। तस्य सूत्रे यदस्ति तावदेव। लौकिकप्रयोगेषु न भवति तथा। समाहारद्वन्द्वः भवति चेत् नपुंसकलिङ्गे प्रयोगः। तस्मात् ऋदोः इति भवति। ऋदोः इति पञ्चम्यन्तम्, ऋदोः इति पञ्चमी एकवचनम्, अप् इति प्रथमा एकवचनम्। इत्युक्ते तत्र किं भवति, ऋकारान्तवर्णेभ्यः, ऋकारान्तधातुभ्यः वर्णान्तेभ्यः धातुभ्यः अप् प्रत्ययः भवति। खञः अपवादः, खञः अपवादः, पूर्वोक्त खञः। वित्तरणं स्वरार्थं, तर्हि पूर्वं ऋतौ अच्चिति उक्तम्, अत्र अप्पिति उक्तम्। तदगतरूपे तु कोऽपि भेदः नास्ति चेत् अस्मान् किमर्थं पृथा पीडयति इति प्रश्नः भवति। यदा अप्पिति वदति चेदपि अच्चिति वदति चेदपि रूपे तु कोऽपि भेदः नास्ति। भवन्तः किमर्थं पञ्चसूत्राणि कृत्वा पीडयति इति चेत् प्रत्ययं कृत्वा आशयः एषः अस्ति। चि इति चित् भवति, स्वरः भिन्नः भवति। पित् भवति चेत् तत्र स्वरः भिन्नः भवति। तदर्थमेव स्वरनिमित्तं तत्र अनुबन्धेषु भेदः। अन्यथा तु खञ् मध्ये अपि एवमेव अस्ति खलु। खञ् प्रत्ययः भवति, नित् भवति, नित् भवति चेत् आदिवृद्धि इत्यादि मार्किङ्ग् भवति तत्र। तदर्थमस्ति। एकैकस्य अनुबन्धस्य एकैकं प्रयोजनमस्ति तत्र। एवमस्ति। अनुबन्धानां प्रयोजनविषये पुस्तकानि अपि सन्ति, भवन्तः द्रष्टुं शक्नुवन्ति। काशिका ऋकारान्तेभ्यः वर्णान्तेभ्यः च अप् प्रत्ययः भवति, खञः अपवादः। पित्करणं स्वरार्थम् इति। तत्र कानिचन उदाहरणानि सन्ति। तत्र करोति इति करः, दीर्घ ऋदोरप् अस्ति भो। आं ऋदोरप् ऋदोरप् इति वदामि। ऋदोरप् ऋकारान्तमस्ति तत्र। अत्रापि ऋ इति पश्यतु, किञ्चित् तद् ध्यानं यच्छतु। ऋ इति अस्ति, ऋदोरप् अस्ति खलु, दीर्घरुवर्णान्तः। तत्र धातोः उवर्णान्तधातोः अप् प्रत्ययः भवति इति अस्ति। अत्र पश्यामः, ऋ वर्णान्तात् उवर्णान्तात् अप्। करः कृधातु, कृधातु तो विशेषतः कृधातु, कृधातोः आ गुणः काले आ कर इति भवति। कर सुप्रत्यये रुक्ते विसर्गे करः इति रूपं भवति। एवमेव अन्ये शब्दाः। करः इति, करः इत्यस्य करणं करः इति अस्ति। करणं करः, करणं करः इति वदति। तत्र करः इति हस्तं नास्ति, अत्र करः इत्यस्य अर्थः। यदा तत्र यत्किमपि एवमेवं विश्लेषणं यत्र इतस्ततः स्थापयति, विकिरति इति वयं वदामः, तादृशार्थे विश्लेषणमस्ति। करणं करे करः। तत्र एतदहं मुद्रणं कर्तुं न शक्नोमि इति कृत्वा अहम् अत्र स्थापितवान्। अन्यथा तत्र कृ धातु, कृ इति धातुः अस्ति। इदम् अहं दर्शयामि एकक्षणं। कारण करः इति तत् कृ धातुः अस्ति चेत् भिन्नः विषयः। एकक्षणम्। एतदस्ति कृ वृक्षे, एतदस्ति धातु कृ इति धातुः एतदस्ति। किरति, किरति इत्यर्थः एतदस्ति। अहं यदा मुद्रणे परिष्कारं करिष्यामि तदा, अन्यथा भवन्तः अपि तत् नोट् कृत्वा स्थापयन्ति, पुनः दोषः भवति। अहं करेक्ट् करिष्यामि। एवमस्ति, एवमस्ति। कृ इति धातुः अस्ति। ऋकारान्तधातुः अस्ति, तस्मात् एवं कर इति भवति। रैट्। एवमेवम् अपर ऋकारान्तधातुः अस्ति गृ इति धातु, गृ धातु। गृ धातोः अपि एवमेवं भवति। गृ धातु कस्मिन् अर्थे अस्ति, निकरणे अर्थे अस्ति। गृ धातु एतदस्ति, गृ धातु। इदानीम् अहं तस्य टेक्निक् ज्ञातवान्। अहम् अर्थं टैप् करोमि, तर्हि धातुः आगच्छति। गिरति गिलति इति आगच्छति। पश्यतु, गिरति गिलति इति प्रयोगः
कः धातुः अस्ति? गृ धातु। गृ धातु भवति। अत्र गृ धातु भवति, समानमेव अस्ति भवति। अत्रैव गृ धातु इति करोति चेत् गृ प्लस् आ गिरा एवं भवति। गरः इति भवति। निगरणं, निगरणम् इत्यर्थः। स्वालो इत्यर्थे निगरणम् इत्यर्थे। एवमेवं श्र धातु, श्र धातु हिंसायां, श्र धातु हिंसायाम् इति। श्र धातु हिंसायाम् इति अर्थात् धातुत्रयं ऋकारान्त धातवः। अत्र श्र हिंसायाम् इति अस्ति। तत्र अप्पु प्रत्ययः भूत्वा शरः इति रूपं भवति। शरः हिंसा इत्यर्थः। शरः इत्युक्ते हिंसा इत्यर्थः। तस्मादेव शरः इति शब्दः अपि निष्पन्नः, न शरः इति हिंसार्थे अस्ति खलु तत्। करः, गरः, अनन्तरं शरः इति त्रयः शब्दाः ऋकारान्तस्य उदाहरणं। यु अनन्तरं लु इति धातुद्वयं, स्तु अनन्तरं पु इति धातुद्वयम्। एवं चत्वारः ऊकारान्त धातोः, उकारान्त धातोः उदाहरणं भवति। उकारान्त धातोः उवर्णान्तस्य उदाहरणम् अस्ति। उवर्णान्त इत्युक्ते तत्र ह्रस्वदीर्घ इति विषयः नास्ति। तत्र पश्यतु, प्रथममस्ति यवः। यवः इत्यस्य किं भवति? यवः इत्यस्य यु यवने यु धातु अस्ति खलु। यु धातु अपि अस्माभिः पूर्वं दृष्टमस्ति। यु मिश्रणामिश्रणयोः इति अस्ति। यु मिश्रणामिश्रणयोः इति पश्यतु। यु धातोः इदानीं अहं प्रक्रियां न वदामि, भवन्तः अवगन्तुं शक्नुवन्ति। यु धातोः अ इति प्रत्ययः अप्प यु आ, गुणे यो आ, अवादेशे यव इति रूपं भवति। लू धातु एतदपि दृष्टं। लू धातु अस्ति लू लवने, लूञ्छेदने, लवनार्थक धातु छेदने अर्थे। तर्हि लू धातु, लूतः आ, तत्र गुणः भवति लो लव इति भवति। स्तू धातु, स्तू धातोः स्तवनम् अर्थः। तत्र स्तु आ, स्तो आ, स्तव स्तवः। पूज्य धातु पवनम् अर्थः, पूज्य पवने। तत्र पू धातु पो आ, पव आ, पव इति रूपाणि भवन्ति। समानरूपाणि इति कृत्वा अहम् इदानीं तस्य रूपसिद्धिं विशेषतया न दर्शयामि। तावत् उक्त्वा अग्रे गच्छामः। वृक्षासनयोर्विष्टरः इति अस्ति। वृक्षासनयोर्विशिष्टः। ऋतोरपित्यस्य बालमनोरमां किञ्चित् एकवारं भवन्तः द्रष्टुं शक्नुवन्ति। पञ्चम्यर्थे षष्ठी। ऋत् उ अनयोः समाहारे सौत्रं पुंस्त्वं ऋदन्तात् उवर्णान्तात् अप्पु स्यात् भावे अकर्तरि च कारके इत्यर्थः। कञ्जपवादः। एतदेकवारं नोट् कुर्वन्तु। ऋतोरपित्यस्य बालमनोरमा, बालमनोरमायां तत्र उक्तमस्ति ऋत् उ अनयोः समाहारे सौत्रं पुंस्त्वम्। एतदहम् उक्तवान् सौत्रं पुंस्त्वम् इति विषये। सौत्रं पुंस्त्वम्, अनन्तरं पुनः सौत्रं पुंस्त्वं ऋदन्तात् उवर्णान्तात् अप् स्यात् भावे अकर्तरि च कारके इति उक्तम्। तावदेव तत्र वक्तव्यमस्ति। खञ्जपवादः। अग्रिमं सूत्रमस्ति। तत्र अग्रिमसूत्रविषये अत्र किमपि न उक्तं, तद् एवमेव। किं सूत्रमस्ति? वृक्षासनयोर्विष्टरः इति। कारणम् इदं सूत्रम् आनुषङ्गिकं सूत्रम्। आनुषङ्गिकं सूत्रमस्ति अष्टमाध्यायस्य, अर्थात् किं वदामः, मूर्धन्यादेशविधायकं सूत्रं सकारस्य। षकारविधायकं सूत्रं, मूर्धन्यादेशविधायकं सूत्रम्। अनयोः विपूर्वस्य स्त्रः किं भवति? षत्वं निपात्यते इति उक्तम्। अनयोः, अनयोः इत्युक्ते अनयोः विपूर्वस्य, अनयोः इति वृक्ष तथा आसनम्, उपवेशनस्थानम्, आसनम् इति वृक्ष अनन्तरम् आसने अर्थे गम्यमाने विपूर्वक स्त्र धातोः अच् प्रत्ययः भवति चेत् तस्मात् सकारस्य
षकारादेशः निपातितः अस्ति अनेन सूत्रेण। उपवेष्टुं यत् चटाई इत्यादि यत् उपवेशनार्थं वयम् आसनमिति वदामः खलु, यत् उपवेशनार्थं यद् उपकरणम् उपयुज्यते चटाई इत्यादिकं तद् आसनमिति तस्मिन् अर्थे। अनन्तरं वृक्षः इत्यर्थे, विष्टरः इति शब्दस्य वृक्षः इत्यपि अर्थः अस्ति, आसनम् इत्यपि अर्थः अस्ति, उपवेशनस्थानम् इत्यपि अर्थः अस्ति। अनयोः विपूर्वस्य स्रः, विपूर्वस्य स्त्रः इत्युक्ते स्त्रधातोः इत्यर्थः। आस्तरणम् इत्यादि शब्दः भवति खलु, स्त्रधातु, स्त्रधातोः तत्र किं भवति, स्त्र इति धातोः किं भवति, ऋदोरप् इति सूत्रेण तत्र अप् प्रत्ययः भवति एव। स्त्रन्य आच्छादने इति धातु, स्त्रन्य आच्छादने इति धातुः अस्ति। तत्रापि स्त्र इति करोति वा, स्त्र इति भवति कृत्वा प्रेषयितुं शक्नोति? तत्र एवं प्रक्रियां दर्शयामि, अहं प्रक्रियां दर्शयामि। व तत्र वि उपसर्गपूर्वक, वि वे तत्र वि उपसर्गपूर्वक किं भवति, विपूर्वस्य स्त्रञः इति अस्ति। विपूर्वस्य एवं भवति खलु, मम अहं मुद्रणं करोमि चेत् एतावदेव आगच्छति। अहं पश्यामि, रैट्, ओके, थैंक यू। भवती अपि तत्र ह्रस्वः वा दीर्घः वा? अयं दीर्घः। अस्तु, तर्हि तत्र एवमस्ति, पश्यतु, स्त्र इति अस्ति, तत्र स्त्र इति स्त्र धातु भवति, स्त्र आच्छादने इति धातुः अस्ति। पश्यतु, स्त्रण्य धातु, स्त्रण्य आच्छादने इति क्रादिगणे स्तृणाति, स्तृणीतः, स्तृणन्ति इति अस्ति। स्तृणासि, स्तृणीतः, स्तृणीथ इति अस्ति। तर्हि एवं स्त्र धातु भवति। स्त्र धातु वि उपसर्गः ऋतोरप् इति सूत्रेण, ऋकारान्त धातुः अस्ति खलु, तत्र अप् प्रत्ययः, अप् प्रत्ययः भवति। तर्हि तत्र किं भवति, स्त्र इत्यस्य गुणः भवति स्तर् इति भवति। तर्हि वि स्तर इति भवति, विस्तर इति पर्यन्तं भवति। विस्तर इति भवति चेत् इति तस्मात् तस्य सकारस्य षकारादेशः भवति। विस्तर इति स्थिते अनेन सूत्रेण किं भवति, वृक्षासनयोर्विष्टरः इति सूत्रेण अत्र सकारस्य षकारादेशः भवति। तर्हि वि इति षकारादेशः भवति, षकारादेशः भवति। विष इति भवति, विष तर इति अहं किञ्चित् स्वतन्त्रं लिखितवान् अवगमनसामर्थ्याय। विष्टरः इति भवति, षकारयोगेन तकारस्य स्थाने टकारादेशः भवति, तत्तु वयं जानीमः। कारणं तत्र विस्तर इति भवति, सकारस्य निपातनेन तत्र षकारः, तर्हि तत्र ष्टुत्वं भवति, तकारस्य ष्टुत्वं भवति। तकारस्य ष्टुत्वं भवति चेत् वि ष त र इति भवति। प्रकारात् सुप्रत्यये रुक्ते विसर्गे विष्टरः इति रूपं भवति, विष्टरः इति भवति। विष्टरः इति वृक्षासनयोर्विष्टरः इति एवमस्ति। वृक्षासनयोर्विष्टरः इति अस्ति। तेन अनयोः विपूर्वस्य स्त्रः षत्वं निपात्यते, विष्टरो वृक्ष आसनं च, वृक्षेत्यादि किम् इति अस्ति। तर्हि अन्येषु अर्थेषु यदा वृक्ष अथवा आसनम् इत्यर्थः नास्ति तर्हि तत्र अयं षकारः न निपात्यते। तर्हि विस्तरः इत्येव भवति। यदा वाक्यस्य विस्तरः, वाक्यविस्तरः इति भवति। वाक्यविस्तरः इत्यत्र पश्यतु, वाक्यस्य विस्तरः
तत्र तु किं नास्ति, तत्र तु अयं विषयः सकारस्य षकारः इति निपातनं नास्ति, कारणम् अत्र अर्थः वृक्षार्थो वा आसनार्थो वा नास्ति, वाक्यस्य विस्तरः इत्यस्ति, तत्र अयम् अर्थः नास्ति, तस्मात् तत्र सकारस्य षत्वं न भवेत् इति तत्र एतत् कृतम्। अग्रिमं सूत्रं ग्रह वृ दृ नि ष्टि गमश्च इति सूत्रम्। तत्र ग्रहश्च वृश्च दृश्च निश्चिश्च गम च येषां समाहारद्वन्द्वात् तत्र ग्रह वृ दृ निश्चि गमः इति पञ्चमी। पंचमी अस्ति ग्रह वृ दृ निश्चि गमः इति पंचमी एकवचनं। च इति अव्ययम्, च इत्यनेन अप् अनुवर्तते, ऋदोरप् इति अप् अनुवर्तते। कृत् अप् प्रत्यय विधायकं सूत्रं केभ्यः धातुभ्यः ग्रह धातु वृ धातु दृ धातु अनन्तरं निस् पूर्वक ची धातु गम धातु एतेभ्यः ग्रहादिभ्यः धातुभ्यः अप् प्रत्ययः भवति, खञः अपवादः इति। निश्चिनोतेः इति अचः अपवादः एरच्, निश्चिनोतेः तु निश्चि इति एरच् इत्यस्य अपवादः, अच् इत्यस्य अपवादः, अन्य सर्वं खञः अपवादः। तत्र पश्यतु भवन्तः, ग्रह वृ दृ निश्चि गम येषां द्वन्द्वः अप् स्यादिति शेषः, अप् स्यादिति। खञ्चोरिति अजपवादः इति तत्र निष्पूर्वाच्चेयः अजपवादः इतरेभ्यस्तु खञपवादः इति। तत्र एवमस्ति, तत्र तदेव अहम् उक्तवान्, खञ्चोर् अपवादः इति उक्तं, तत् सूत्रे उक्तं खलु, खञ्चोर् अपवादः। खञ्चोर् अपवादः इत्युक्ते, खञ्चोर् अपवादः इत्युक्ते कः अर्थः? नीपूर्वक ची धातोः प्राप्तः अच् तथा अन्य धातु प्राप्त खञ् इति अपवादः इति अस्ति, खञ्चोर् अपवादः। ची धातोः अचः अपवादः, अन्यत्र खञः अपवादः इत्यर्थः। एकैकशब्दः ग्रहः इति अस्ति, ग्रह धातु ग्रह उपादाने इति धातु, ग्रह उपादाने इति धातु, ग्रह उपादाने धातोः अप् प्रत्ययः भवति चेत् ग्रहः इति रूपं। वृञ्जवरणे इति धातु, वृञ्जवरणे इति धातोः वरः, दृहिंसायाम् इति धातोः दरः। एतद् वक्तव्यं नास्ति, कारणम् इदानीम् एतत् सर्वं बहुवारम् आगताः धातवः, तेन इदानीं न, अर्थात् ग्रहधातुः आगतं, वृञ्जवरणे दृहिंसायाम् आगतं, दृहिंसायां दरः, नि उपसर्ग निस् उपसर्गपूर्वक चिञ् चयने निश्चयः अपप्रत्ययः। गमः गम्लगतौ, गम्लगतौ इति गम धातु, गम धातोः अप् गमः इति भवति, गमः इति भवति। एतावत् तस्य उदाहरणानि सन्ति सूत्रस्य साक्षात्। ग्रहः वरः दरः निश्चयः गमः इति पर्यन्तं तत्र एवं तावत्पर्यन्तम् एतस्य उदाहरणानि, साक्षात् उदाहरणानि सूत्रस्य। इदं सूत्रं किञ्चित् एवमस्ति, वार्तिकसमृद्धमस्ति, तत्र वार्तिकानि सन्ति, कानिचन वार्तिकानि सन्ति, वशिरण्योरुपसङ्ख्यानम्, अनन्तरं खञर्थे कविधानम्, अनन्तरं द्वित्वप्रकरणे के कृञादीनाम् इति वक्तव्यम् इत्यादि वार्तिकानि सन्ति। एतद् वयम् अग्रिमे वर्गे वयं पश्यामः। इदानीं वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।